श्री गुरुभ्यो नमः। हरिः ओम श्री गणेशाय नमः। श्रीमात्रे नमः। ओम कामेश्वर मनोहरायै नमः। श्रीमद्देवी भागवत महापुराण मूल पारायणम स्कंदम 1 अध्यायम 14 शुकर उत्पत्ति। ओं नमश्चण्डिकायै सूत उवाच दृष्ट्वा तामसितापाङ्गीं व्यासश्चिन्तापरोऽभवत्। किं करोमि न मे योग्य देवकन्येयमप्सराः एवं चिन्तयमानं तु दृष्ट्वा व्यासं तदाप्सराः भयभीता हि सज्जाता शापं मा विसृजेदयं सा कृत्वा शुकीरूपं निर्गता भयविह्वला। कृष्णस्तु विस्मयं प्राप्तो विहङ्गीं तां विलोकयन् कामस्तु देहे व्यासस्य दर्शनादेव सङ्गतः मानो अतिविस्मितं जातं सर्वगात्रेषु विस्मितः। स तु धैर्येण महता निगृह्णन् मानसं मुनिः न शशाक नियन्तुं च स व्यासप्रसृतं मनः बहुशो गृह्यमाणं च घृताच्चामोहितं मनः भावित्वान् नैव विधृतं व्यासस्यामिततेजसः मन्थनं कुर्वतस्तस्य मुनेरग्निचिकीर्षया अरण्यामेव सहसा तस्य शुक्रमता पतत् सोऽविचिन्त्य तथा पादं ममन्तारणिमेव च तस्माच्छुक समुद्भूतो व्यासाकृतिमनोहरः विस्मयं जनयन् बालः सञ्जातस्तरण्यचः। तेजोरूपी शुको जातः अप्यरणी गर्भसंभवः द्वितीयोऽग्निरिवात्यर्थं दीप्यमानस्वतेजसा विलोकयामास तदा व्यासस्तु मुदितं सुतं दिव्येन तेजसा युक्तं गार्हपद्यमिवापरं गङ्गान्तस्नापयामास समागत्य गिरेस्तदा पुष्पवृष्टिस्तु घाजाता शिशोरुपरि तापसाः जातकर्मादिकं चक्रे व्यासस्तस्य महात्मना देवदुन्दुभयो नेदुः ननृत्साप्सरो गणाः जगुर्गन्धर्वपतयो मुदितास्ते दिग्दृक्षुवः विश्वावसुर्नारदश्च तुम्बुरुशुकसम्भवे अंतरिक्षात् पपातोर्व्यां दण्डकृष्णाजिनं शुभं कमण्डलुस्तथा दिव्यः शुकस्यार्ते द्विजोत्तमाः सद्य स ववृदे बालो जातमात्रो अतिदीप्तिमान् तस्योपनयनं चक्रे व्यासो विद्याविदानवित् उत्पन्नमात्रं तं वेदाः सरहस्या ससंग्रहाः उपतस्तुर्महात्मानं यथास्य पितरं तथा यतो दृष्टं शुकीरूपं घृताच्या संभवे तदा शुकेति नाम पुत्रस्य चकार मुनिसत्तमः बृहस्पतिमुपाध्यायं कृत्वा व्याससुतस्तदा व्रतानि गुरवे दक्षिणां दत्त्वा समावृतो मुनिस्तदा आजगामि पितुः पार्श्वं कृष्णद्वैपायनस्य च दृष्ट्वा व्यासशुकं प्राप्तं प्रेम्णोत्थाय ससंभ्रमः आलिलिङ्गमुहुर्घ्राणं मूर्ध्नि तस्य चकारः पपृच्छ कुशलं व्यासः तथा चाध्ययनं शुचिः आश्वास्य स्थापयामास शुकं दद्राश्रमे शुभे धारकर्म ततो व्यासः शुकस्य पर्यचिन्तयत् कन्यां मुनिसुतां कान्ताम् अपृच्छद् ददिवेगवान् शुकं प्रागसुतं व्यासो वेदो अतीतस्त्वया नघ धर्मशास्त्राणि सर्वाणि गुरु
अपुत्रस्य गतिर्नास्ति स्वर्गो नैव च तस्मात् पुत्र महाभाग कुरुष्वाद्य गृहाश्रमं कृत्वा गृहाश्रमं पुत्र सुखिनं कुरु मां शुक आशा मे महती पुत्र पूरयस्व महामते तपस्तप्त्वा महाघोरं प्राप्तोऽसि व्यमनो निजः देवरूपी महाप्राज्ञ पाहि मां पितरं शुक सूत उवाच इति वादिनमप्याशो प्राप्तप्राह शुकस्तदा विरक्तसोतिरक्तं तं साक्षात् पितरमात्मनः शुक उवाच किं त्वं वदसि धर्मज्ञ वेदव्यासो महामुन्मते तत्त्वेन व्यासोवाच त्वदर्थं यत्तपस्तप्तं मया पुत्रशतं समाः प्राप्तस्त्वं च अतिदुःखेन शिवस्याराधनेन च ददामि तव वित्तं तु प्रार्थयित्वा भूपतिं सुखं भुङ्क्ष्व महाप्राज्ञ प्राप्य यौवनमुत्तमं शुक उवाच किं सुखं मानुषे लोके ब्रूहि तात निरामयं दुःखविद्धं सुखं प्राज्ञा न वदन्ति सुखं किल स्त्रियं कृत्वा महाभाग भवामि तत्त्वशानुगः सुखं किं परतन्त्रस्य स्त्रीजितस्य विशेषतः कदाचिदपि मुच्येत लोहकाष्ठाधियन्त्रितः पुत्रधारे निबद्धस्तु न विमुच्येत विन्मूत्रसम्भवो देहो नारीणां तन्मयस्तथा कप्रीतिं तत्र विप्रेन्द्र विबुधः कर्तुमिच्छति अयो निजोऽहं विप्रशेयो नौ मे कीदृशी मतिः न वाञ्छाम्यहमग्रेऽपि यो नावेव समुद्भवं वित्सुखं किमु वाञ्छामि त्यक्त्वात्मसुखमद्भुतम् आत्मारामच्च भूयोऽपि न भवत्यतिलोलुपः प्रथमं पठिता वेदा मया विस्तारिताच्यते हिंसा मयास्ते पठिताः कर्ममार्गप्रवर्तकाः बृहस्पति गुरुप्राप्तः सोऽपि मग्नो गृहार्णवे अविद्याग्रस्तहृदयः कथं तारयितुं क्षमः रोगग्रस्तो यथा वैद्यः कृत्वा प्रणामं गुरवे त्वत्समीपमुपागतः त्राहि मां तत्त्वबोधेन भीतं संसारसर्पतः संसारेऽस्मिन् महाघोरे भ्रमणं नपचक्रवत् न च विश्रमणं क्वापि सूर्यस्येव दिवानिशि किं सुखं तात संसारे निजतत्त्वविचारणात् मूढानां सुखबुद्धिस्तु वित्सुकीटसुखं यथा आधीत्य वेदशास्त्राणि संसारे रागिणश्चये तेभ्यः परो न मूर्खोऽस्ति स धर्माश्वाश्वसुकरैः मानुष्यं दुर्लभं प्राप्य वेदशास्त्राण्यधि न बाध्यते यः संसारे नरो माया गुणैस्त्रिभिः स विद्वान् स च मेधावी शास्त्रपारं गतो हि सः किं वृथाध्ययनेनात्र दृढबन्धकरेण च पठितव्यं तदेवाशु मोचयेद्भवबन्धनात् गृह्णाति पुरुषं यस्मात् गृहं तेन प्रकीर्तितं क्व सुखं बन्धनाघारे तेन भीतोऽस्म्यहं पितः ये बुधा मन्दमतयो विधिना मुषिताश्च ये ते प्राप्य मानुषं जन्म पुनर्बन्धं विशन्त्युत व्यास उवाच न गृहं बन्धनागारं बन्धनेन च न्यायगतधन कुर्वन् वेदोक्तं विधिवत्क्रमात् गृहस्थोऽपि विमुच्येत श्राद्धकृत् सत्यवाग्शुचिः ब्रह्मचारी यतिश्चैव वानप्रस्थो वृतस्थितः गृहस्थं समुपासन्ते मध्याह्नातिक्रमे सदा श्रद्धया चान्नदानेन वाचा सूनृतया तथा
कुर्वन्ति धर्मस्था गृहाश्रमनिवासिनः गृहाश्रमात् परो धर्मो न दृष्टेन च वैश्रुतः वसिष्ठादिभिराचार्यैः ज्ञानिभिः समुपाश्रितः किमसाध्यं महाभाग वेदोक्तानि च कुर्वतः स्वर्गं मोक्षं च सञ्जन्म देवान् पितॄन् मनुष्यां च सन्दर्प्य विधिवत्सुत पुत्रमुत्पाद्य धर्मज्ञ संयोज्य च गृहाश्रमे त्यक्त्वा गृहं वनं गत्वा कर्तासि व्रतमुत्तमं वानप्रस्थाश्रमं कृत्वा सन्न्यासं च ततः परम् इन्द्रियाणि महाभागमादकानि सुनिश्चितम् अदारस्य दुरन्तानि पञ्चैव मनसा सह तस्मादारान् प्रकुर्वीत तज्जयाय महामते वार्धके तप अतिष्ठेधि इति शास्त्रोदितं वचः विश्वामित्रो महाभाग तप कृत्वादिदुश्चरं 3 वर्षसहस्राणि निराहारो जितेन्द्रियः मोहितश्च महा दृष्ट्वा दाशसुतां कालीं पिता मम पराशरः कामबाणार्दितः कन्यां तां जग्राहोडुपे स्थितः ब्रह्मापि स्वसुतां दृष्ट्वा पञ्चबाणप्रपीडितः धावमानश्च रुद्रेण मूर्छितश्च निवारितः तस्मात् त्वमपि कल्याण कुरु मे वचनं हितं कुलजां कन्यकां वृत्वा वेदमार्गं समाश्रय इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे व्यासेन गृहस्थधर्मवर्णनं नाम 14दशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।